व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अधुना एकः पूर्वपरयोः इति सूत्रविषये विचारः प्रवर्तते। अत्र अन्तादिवचित सूत्रविषये तत्र अयमेव विचारः साम्प्रतं चलति यत् अत्र सूत्रे यः एकादेशः अत्र कृतः वर्तते तत्र एकग्रहणस्य का आवश्यकता वर्तते इत्येव प्रसङ्गः प्रचलति। एतद्विषये विचारः प्रवर्तितः यत् लोके वेदे च अनयोज्ञानात् अत्र सिद्धं भवति धर्मोपदेशने। यतो हि एतत् शास्त्रं धर्मोपदेशनं शास्त्रं वर्तते। धर्मोपदेशने तस्मिन् शास्त्रे अन्वेन शास्त्रार्थः सम्प्रति यथा तत्र लोके ब्राह्मणः हन्तव्यः सुरा न पेयः इत्यत्र ब्राह्मणमात्रं न हन्यते सुरामात्रं न प्रीयते। एवं रूपेण तत्र स्वयमेव तत्र स्वरूपस्य ज्ञानं स्यात् एक ग्रहणस्य आवश्यकता नास्ति इत्युक्तं वर्तते। एवमेव अत्र द्वितीयः पक्षः वर्तते। उभयथा हि लोके दृश्यते अवयवनापि शास्त्रार्थसम्प्रत्ययः अनवयवनापि। यथा अत्र अग्न्याधानं भवति, बसन्ते ब्राह्मणः अग्नि आदधीत्। तो अग्न्याधानं किमर्थं भवति? यज्ञमुखप्रतिपत्त्यर्थं। यज्ञमुख इत्यस्य भवति यज्ञद्वारम्। तत्र यज्ञद्वारं किं भवति? अग्निः। अग्निः एव हविः गृह्णाति, तच्च हविः देवैः गृह्यते। अतएव तत्र ब्राह्मणग्रन्थेऽपि कथितं वर्तते अग्निर्देवानां मुखमिति इत्युक्तम् अस्ति। अतः अग्निमुखप्रतिपत्त्यर्थम् अग्न्याधानमत्र कृतं वर्तते। सकृताधाय कृतः शास्त्रार्थः तत्र यज्ञमुखं प्रतिपद्यते। एवं अवयवेन शास्त्रार्थः सम्प्रतीयते। यथा गर्भाष्टमे ब्राह्मणः उपनयः इत्युच्यते। उपनयनं भवति संस्कारार्थम्। अयम् उपनयन संस्कारः एकवारमेव क्रियते, नहीं वारं वारं तत्र संस्कारः भवति। अतः अवयवेन एतत् कार्यं सम्पद्यते। एवमेव तत्र पूर्वयाः ब्राह्मणाः प्रत्युत्थेव अस्मात् पूर्वयाः ये ब्राह्मणाः वर्तन्ते यदते आगच्छन्ति तदा तान् प्रति प्रत्युत्थानं विधीयते।
उक्तमपि मन्वादि स्मृतिषु ऊर्ध्वं प्राणाः ह्युत्क्रामन्ति यूना स्थविरम् आयति प्रत्युत्थानाभिवादाभ्यां पुनस्तान् प्रतिपद्यते। यदा कश्चन पूर्वयः ज्येष्ठः वरिष्ठः गुरुः आचार्यः पितरः मातरः आयान्ति तदा अस्माकं प्राणाः उत्क्रामन्ति ऊर्ध्वं गच्छन्ति। तर्हि किं करणीयं? यः युवः वर्तते अल्पावस्था युक्तः वर्तते सः उत्थाय तान् अभिवाद्य स्वीयान् प्राणान् स्वस्थाने स्थापयति प्रत्युत्थानाभिवादाभ्यां पुनस्तान् प्रतिपद्यते। तो एवं कार्यमिदं पूर्वयो मात्रे प्रसक्तं वर्तते। अतः अत्रापि अनवयवेन शास्त्र संप्रतीयते। तो एवं अवयव विषय वर्तते अनवय विषय वर्तते शास्त्रार्थः। अत्रापि उक्तं वर्तते यद् वसन्ते ब्राह्मणोऽग्निष्टो मादिभिः कृतिभिर्यजेत् तत्र इज्जायाः किञ्चित् प्रयोजनम् उच्यते यत् स्वर्गे लोके अप्सरसः एनं जाया भूत्वा उपशेरते द्वितीयस्याश्च तृतीयस्याश्च इज्जायाः फलं भवितुमर्हति अतोऽत्रापि यवनेन शास्त्रः सम्प्रतीयते इति शास्त्रविषये कथितं वर्तते। एवं शब्दज्ञानविषये प्रयोजनम् उक्तं वर्तते। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः शास्त्रेण सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति इत्युक्तमस्ति। अत्र अनेन ज्ञायते यत् एतेषां प्रयोगाणाम् अवयवेनापि तत्र कार्यस्य प्रतिपत्तिर्भवति अनवयवेनापि भवति। उभयस्य तत्र सादृश्यस्य स्वरूपस्य सत्त्वात् अतः यादृशः प्रसंगः तदनुसारेण तस्य विषये यथार्थस्थितिः चिन्तनीया भवति इत्युच्यते। अग्रे तावत् विचारः प्रतिपद्यते अथ पूर्वपरग्रहणं किमर्थम्। अत्र सूत्रे एकः पूर्वपरयोः इति सूत्रे पूर्वपरग्रहणस्य का आवश्यकता वर्तते किं प्रयोजनं वर्तते। वार्तिककारः कथयति पूर्वपरग्रहणं परस्य आदेशप्रतिषेधार्थम्। पूर्वपरग्रहणम् अतएव विहितं वर्तते यत् परस्य आदेशः न स्यात्। कुत्र परस्य आदेशः प्राप्यते? यथा आद्गुणः इति सूत्रं वर्तते। आद्गुणः इत्यस्मिन् सूत्रे इकोणिचित्यतः अचि इति अनुवर्तते। अत्र तेन आद्गुणः अचि इति भवति यदा पूर्वपरयोः इति ग्रहणं न क्रियते। एकः एव इत्येवं सूत्रं वर्तते। एकः पूर्वपरयोः इत्यत्र एकः इत्येव सूत्रं। तो आत् परस्य अचि एकः गुणः इति भवति। तत्र उभयनिर्देशे पंचमी निर्देशो बलीयान् इत्यस्य नियमसत्त्वात् अत्र आत् इति पंचमी निर्देशः अचि इति सप्तम्यन्त निर्देशः। तेन पंचमी निर्देशः बलवान् भवति। तेन अचि इति सप्तम्यन्त पदस्य षष्ठ्यन्तत्वेन विपरिणामः भवति। तेन आत्परस्य अचः एकः गुणः भवति इति अर्थः स्यात्। तेन केवलम् अत्र उपधन इन्द्रः इत्यत्र इन्द्रघटकस्य इकारस्य स्थाने एकारः गुणः अत्र स्यात्। उपघटकस्य अकारस्य अत्र न स्यात् इति अयं दोषः प्रवर्तेत। एतदर्थम् अत्र पूर्वपरग्रहणम् इति करणीयम् इति वदति। अत्र कात्यायनः तथैव व्याख्यानं तस्य विदधाति। भाष्यकारः पूर्वपरग्रहणं क्रियते परस्य आदेश प्रतिषेधार्थं परस्य आदेशः मा भूत्
आद्गुणः इति कथं च प्राप्नोति इति पूर्वं तत्र अत्र कथं च प्राप्नोति इति विषये अत्र प्रश्नः जातः, यस्य समाधानम् अस्माभिः विहितं। किन्तु भाष्यकारः अपि तादृशं समाधानं प्रस्तौति। पंचमी निर्देष्टाधिपरस्य आत् इति पंचमी निर्देशस्य सत्वात् पंचमी निर्देशाद्धि परस्य कार्यम् उच्यते। परस्य कार्यं भवति तद् यथा पूर्वं यत्र कार्यं वर्तते तत् निर्दिशति। द्व्यन्तरूपसर्गेभ्यो अप् इति द्व्यन्तरूपसर्गेभ्यः अप् इति इत्यत्र किमस्ति? अत्र उपसर्गेभ्यः इति पंचम्यन्तं पदं वर्तते। अत्र एतद्विषये एतस्य सूत्रस्य अर्थः पूर्वं ज्ञातव्यः वर्तते। तत्र एतस्य सूत्रस्य अर्थः भवति यत् अत्र तत्र षष्ठ्यर्थे अत्र प्रथमा वर्तते अप इति। तेन एभ्यः द्व्यन्तरूपसर्ग्याः परस्य अपस्य ईत् स्यात्। तो अपस्य ईत् स्यात् इत्युच्यते अत्र आदेः परस्य इति रीत्या अत्र अप इति घटकस्य अकारस्य ईत्वे दीपम् अन्तरीपम् एवं तत्र प्रयोगाः भवन्ति। समीपं प्रतीपम् एवं प्रयोगाः अत्र जायन्ते। तत्र अपः इति यत् प्रथमान्तं पदं तस्य षष्ठन्तत्वेन विपरिणामः भवति। तथैव अत्रापि अचि इत्यस्य विपरिणामः स्यात् इति अत्रुक्तं वर्तते। षष्ठी निर्देशार्थं तु षष्ठी निर्देशार्थं च पूर्वपरग्रहणम् अत्र क्रियते। न षष्ठ्याः निर्देशः स्यात्। षष्ठी निर्देशो यथा प्रकल्पेत षष्ठी निर्देशः प्रकल्पेत इत्यत्र निर्देशः निर्दिष्टम् इति तात्पर्यं वर्तते। अत्र षष्ठी निर्देशार्थम् अर्थात् निर्देशार्थम् इत्यर्थः। तु इति शब्दः अत्र च शब्दार्थे वर्तते। अर्थात् षष्ठी निर्देशार्थं च इति तात्पर्यं वर्तते। कथम्? अनिष्ट निवृत्ति इष्ट सिद्धिश्च प्रयोजनम्। प्रयोजनं किमस्ति? अनिष्ट निवृत्ति इष्टस्य सिद्धि। जय श्री राम। अर्थात् यदा पूर्वपरग्रहणं न भवति तदा परस्य आदेशः इति अनिष्टं तस्य निवृत्तिर्भवति। सत्ये तु पूर्वपरयोः उभयोः इष्टस्थानिवत्व सिद्धिः इति इष्टसिद्धि। एतदर्थम् अत्र पूर्वपरग्रहणम् अत्र क्रियते। अपि च अपरमपि अत्र प्रयोजनं प्रकाशयति कात्यायनः भाष्यकारश्च। अनिर्दिष्टे हि षष्ठ्यर्था प्रसिद्धिः अक्रियबाणे हि पूर्वपरग्रहणे अत्र षष्ठ्यर्थस्य अप्रसिद्धिः स्यात्। षष्ठ्यर्थः तत्र नैव दृश्यते। कस्य षष्ठ्यर्थस्य अप्रसिद्धिः? उच्यते स्थाने योगत्वस्य। अर्थात् यत्र षष्ठी निर्देशः भवति तत्र षष्ठी स्थाने योग इति सूत्रेण स्थाने इति पदस्य तत्र सम्बन्धः भवति। अतः कथमत्र
षष्ठी निर्देशः चेन्नास्ति स्थानयोगस्य प्रसंगः भवितुमर्हेत् तदा उच्यते नैष दोषः आतिथि यत् एषा पंचमी तत्र अतिथि सप्तम्यन्तपदस्य षष्ठ्यन्तत्वेन प्रकल्पनं करिष्यते तस्मात् इत्यरसिति सूत्रे एतादृशः विचारः तत्र भाष्ये प्रदत्तः वर्तते तथा अचित्येषा सप्तमी आतिथि पंचम्याः षष्ठीं प्रकल्पयिष्यति तस्मिन् दृष्टे पूर्वस्य इति एवं तर्हि सिद्धे सति यत् पूर्वपरग्रहणं करोति तद्गाप्यति आचार्यः नोभे युगपत् प्रकल्पिके भवतः तात्पर्यं किमस्ति षष्ठी प्रकल्पकत्वं तत्र उभयोः कस्यचित् एकस्य भवति तात्पर्यम् उभय निर्देशे पंचमी निर्देशो बलीयान् इति रीत्या यत्र पंचम्याः अपि निर्देशः वर्तते सप्तम्याः अपि निर्देशः वर्तते तत्र पंचमी निर्देशः बलीयान् भवति फलतः सप्तम्यन्तपदस्य षष्ठन्तत्वेन प्रकल्पनं भवति किन्तु क्वचित् सप्तमी निर्देशः बलीयान् भवति तदा पंचम्याः निर्देशस्य तत्र षष्ठी प्रकल्पकत्वं भवति यथा पूर्वोक्तं दीर्घात् इति सूत्रे एवं तत्र पदान्तात् वा इति सूत्रे च एतादृशी स्थितिः आयाति पूर्वोक्तम् आसीत् तत्र दीर्घात् इति यत् पंचमन्तं पदं वर्तते ततः छेच इति सूत्रात् अत्र छे इत्यस्य अनुवृत्तिर्भवति तेन छेति सप्तम्यन्तपदस्य अत्र तत्र बलीयस्त्वं भवति अस्य दीर्घात् इति पदान्ताद् वा इति पदस्य अत्र षष्ठी प्रकल्पकत्वं भवति तेन तत्र शकारे परे दीर्घस्य तुगागमः भवति पदान्तस्य तुगागमः भवति इत्येव रूपेण तत्र प्रपञ्चितं वर्तते अतः उभय निर्देशे प्रायः इष्टस्थले पंचमी निर्देशो बलीयान् भवति क्वचिच्च सप्तमी निर्देशो अपि बलवान् भवति अतएव अत्र उक्तं यदा पूर्वपरग्रहणम् अस्माभिः क्रियते तर्हि एतस्य प्रयोजनं किं भवति सप्तमी पंचम्योश्च भावात् उभयत्र षष्ठी प्रकृप्तिः तत्र उभय प्रसंगः इति स दोषः न भवति यदा पूर्वपरयोः इति ग्रहणम् अस्माभिः क्रियते अतएव कैयटः अत्र पठति सूत्रद्वय प्रमाणत्वात् द्वे भवेतां प्रकल्पिके षष्ठ्या पंचमी तेनात्र ज्ञापनार्थत्वमाश्रितम् इत्येवं रीत्या अत्र दृश्यते अतएव आनेमुख इत्यत्र ईदाशः इत्यादौ च उभयोः प्रकल्पनं विरुद्धम् अतः एकस्यैव प्रकल्पनं भवति इति अत्र समाहितम् इति सूत्रे तो इत्थम् एकः पूर्वपरयोः इति सूत्रस्य अतीव शोभनं व्याख्यानं भगवता भाष्यकारेण अत्र विहितम् अग्रे तावत् सूत्रं वर्तते अन्तादिवच्च अन्तादिवच्च इति सूत्रस्य विषये तत्र पूर्वं काशिकाकारः अत्र किं वदति कश्च विचारः काशिकाकारस्य इति पूर्वम् अस्माभिः विचार्यते अत्र अन्तादिवच्च इति सूत्रे एकः पूर्वपरयोः इति सम्पूर्णं सूत्रम् अनुवर्तते अतएव अत्र काशिकाकारः वदति एकः इति वर्तते पूर्वपरयोः इति च तेन एकः पूर्वपरयोः इति यः अयम् एकादेशः विधीयते सः पूर्वस्य अन्तवद् भवति परस्य आदिवद् भवति तो पूर्वस्य अन्तवद् भवति परस्य आदिवद् भवति इत्यस्य किं तात्पर्यं भवति उच्यते अत्र यथा तस्य अन्तः आदिर्वः तदन्तर्भूतः तद्ग्रहणेन गृह्यते तद्वत् एकादेशोऽपि तद्ग्रहणेन गृह्यते इत्येषा अतिदेशस्य अर्थः।
जय श्री राम। अर्थात अत्र यह एकादेशः भवति सः पूर्वपरयोः स्थाने भवति। तेन पूर्वस्य पूर्वभागस्य तत्र यः धर्मः तत्र अन्तस्य वर्णे यः वर्तते स तादृश धर्मवान् अत्र एकादेशः भवति। एवं परस्य परभागस्य यः आदिः आदिभागः तन्निष्ठः यः धर्मः तद्धर्मान् एकादेशः भवति इति तात्पर्येण एतस्य सूत्रस्य अर्थः सम्पद्यते। अतएव उक्तम् अत्र यथा तस्य अन्तः आदिर्वा तदन्तर्भूतः यः कश्चन धर्मविशेषः तद् तत्र एकादेशग्रहणेन तस्य तद्धर्मवतः ग्रहणं भवति इति तात्पर्यम्। तो एवं अत्र तदोद एकादेशोऽपि तद्ग्रहणेन गृह्यते अर्थात तद्धर्मत्वेन गृह्यते इत्यर्थः इति अतिदेशः अत्र भवति। अर्थात अतिदेशः प्रवर्तते। यथा ब्रह्मबन्धुः इति पदं वर्तते तो ब्रह्मबन्धीति प्रातिपदिकं ब्रह्मबन्धु इति प्रातिपदिकं वर्तते। अत्र ऊङ् इति अप्रातिपदिकं ऊङ् इति अप्रातिपदिकं वर्तते। तयोः प्रातिपदिक अप्रातिपदिकयोः यः एकादेशः भवति स तत्र प्रातिपदिकस्य अन्तवत् भवति। अर्थात अत्र ब्रह्मबन्धु इति वर्तते। ब्रह्मबन्धु इति प्रातिपदिकं वर्तते। ऊङ् इति अप्रातिपदिकं वर्तते। तत्र पूर्वभागः कः ब्रह्मबन्धु इति तन्निष्ठा धर्मः का प्रातिपदिकत्व धर्मः। तत्र तत्सह प्रातिपदिकत्व धर्मः तत्र ब्रह्मबन्धु इत्यत्र उ घटकः यः उकारः तदवत्तेन तत्रापि वर्तते। एवं ऊङ् इति अप्रातिपदिकत्व धर्मः वर्तते। तो अत्र यः अयम् एकादेशः तस्य तत्र सः पूर्वभागस्य ब्रह्मबन्धु इत्यस्य अत्र तस्य यः अन्तः ऊकारः तन्निष्ठा धर्मः प्रातिपदिकत्व धर्मः तद्धर्मान् अत्र एकादेशः ऊकारः भवति। तेन सम्पूर्णः ब्रह्मबन्धु इति पदम् अत्र शब्दः प्रातिपदिकत्वेन गृह्यते इति तात्पर्यम्। अतएव उच्यते ब्रह्मबन्धु इति अत्र ब्रह्मबन्धु इति प्रातिपदिकम् ऊङ् इति अप्रातिपदिकम् तयोः यः प्रातिपदिकयोः यः एकादेशः सः प्रातिपदिकस्य अन्तवत् भवति। अर्थात् प्रातिपदिकस्य यः अन्तः वर्णः तन्निष्ठः यः धर्मः तद्धर्मान् भवति इत्यर्थः। यथा शक्यते कर्तुं ज्ञाप्रातिपदिकात् इति स्वादिविधिः। तेन अत्र ब्रह्मबन्धु इत्यस्मात् अत्र ज्ञाप्रातिपदिकात् इत्यनेन तस्य अधिकारसत्वात् प्रातिपदिकत्वात् तत्र स्वादिप्रत्ययः सोजस्मु इत्यादि सूत्रेण कर्तुं शक्यते। एवं वृक्षौ इत्यत्र सुप औकारः असुप अकारः। अत्र वृक्षौ इत्यत्र सुप अत्र औकारः वर्तते। असुप अत्र वृक्षघटकः अकारः वर्तते। तयोः शुभशुभो यः एकादेशः औकार रूपः वृद्धि रूपः यः एकादेशः सः सुपः आदिवत् भवति। अर्थात वृक्ष औ इत्यत्र वृक्षघटकः अकारः औ घटकः औकारः वयोः स्थाने वृद्धिरेच इति सूत्रेण वृद्धौ सत्यां वृक्षौ इति भवति। अत्र वृक्ष इति पूर्वभागः यः वर्तते सः अशुभ वर्तते। तद्घटकः यः अकारः सोऽपि अशुभ भवति। अत्र औ इति शुभ भवति। अत्र परादिवद्भावः यदा क्रियते तर्हि परः औ इति तन्निष्ठः धर्मः कः तस् परः औ इति तस्य आदि स्वयमेव वर्तते। यतोहि औकारः एक एव वर्तते इति कृत्वा स एव आदि तन्निष्ठः धर्मः सुप्तधर्मः तादृशधर्मवान् अत्र औ भवति एकादेशः। तो एवं रूपेण आदिवद्भावात् अत्र औकारः सम्पद्यते। तो यथा शक्यते वक्तुं सुबन्तं पदं तेन सुबन्तं पदम् इति वक्तुं शक्यते।
तो इत्थम अत्र अन्तादिवचित सूत्रेण अंतवत् भावोऽपि भवति परादिवत् भावोऽपि भवति। वर्णाश्रय विधौ अन्तादिवत् भावः निश्यते। यदा वर्णाश्रय कार्यं किञ्चित् भवति चेत् तत्र अन्तादिवत् भावोऽपि न भवति परादिवत् भावोऽपि न भवति। यथा खट्वाभिः इत्यत्र खट्वा शब्दः वर्तते। खट्व इति शब्दः, तस्मात् टाप् सति खट्वा इति भवति। अत्र खट्व घटकः यः अकारः, टाप् प्रत्यय घटकः यः आकारः, उभयोः स्थाने अकाशवर्णे दीर्घ इति नेन दीर्घ एकादेशः जायते। अत्र खट्वा इति पदात् इति शब्दात् यदा तृतीया बहुवचने भिस् इति विभक्तिः आयाति, खट्वा भिस् इत्यवस्थायाम् अत्र अन्तादिवच्च सूत्रेण अत्र खट्व इति पूर्वभागः, तस्य यः अन्तः अकारः, तद् घटकः यः धर्मः ह्रस्वावर्णत्वधर्मः, तस्य धर्मस्य अतिदेशः अत्र दीर्घे आ इत्यत्र एकादेशे न भवति। कथम्? अत्र वर्णाश्रय धर्मः भवति। अत्व कत्व खत्व इत्व प्रभृतयः ये धर्मः ते वर्णाश्रय धर्मः। अतः वर्णाश्रय धर्म विधि विषये अत्र अन्तादि भावो न भवति। तेन खट्वाभित्यत्र अतोभिषेयस् अतः परस्य भिस् इत्यस्य ऐस् इति आदेशः भवति। अतः परस्य प्रत्वाभावात् अत्र भिसः स्थाने ऐस् इति आदेशः न भवति। एवमेव अत्र ह्वयते अत्र जुहाव इति संप्रसारण पूर्वत्वस्य आदिवद्भावाभावात् अत्र किं भवति? जुहाव इत्यत्र हा इत्यत्र आत्वं मत्वा आत औडलः इति ढ इति आदेशः न भवति। एवं अस्यै अश्वः अस्याः अश्वः अत्र वृद्धिरेचि इति अत्र वृद्धि न भवति। एवं एङः पदान्तादि इत्यत्र विधौ आदिवद् भावः न भवति। एवं रूपेण अत्र चर्चितम्। अग्रे तावत् काशिकाकारः कथयति पूर्वपरसमुदायः एकादेशस्य स्थाने, अर्थात् एकादेशः कुत्र भवति? पूर्वपरयोः स्थाने भवति। तदस्थाने किं भवति? एकादेशस्य पूर्वपरसमुदायः भवति। स हि तेन निवर्त्यते, तेन एकादेशेन निवर्तते, अर्थात पूर्वपर समुदाय निवर्तते, एकादेशः तत्र आयाति। तत्र अवयवयोः आनुमानिकम् अस्थानित्वम्, अवयवयोः पूर्वपरयोः अत्र यत् अस्थानित्वं वर्तते तत्र कीदृशं वर्तते? आनुमानिकं वर्तते। तदाश्रयं कार्यं स्थानिवद्भावात् अप्राप्तं, तादृशं कार्यं स्थानिवद्भावात् न भवितुमर्हति। एतदर्थम् अत्र अन्तादिवद्भावरूपः अतिदेशः विधीयते इति एतस्य सूत्रस्य मुख्यं प्रयोजनं वर्तते। तस्य प्रयोजनस्य समाधानं स्थानिवद्भावे न भवितुमर्हति इति कृत्वा एतत्सूत्रं भगवता सूत्रकारेण उपदिष्टं वर्तते इति प्रतिपादितं। विचारयामस्तावत् वयम् अन्तादिवचित सूत्र विषये भाष्यग्रन्थं। प्रथममेव प्रश्नः भाष्ये आगतः, किमर्थमिदमुच्यते? एतस्य सूत्रस्य का आवश्यकता वर्तते? तत्र अयं प्रश्नः कथं सञ्जातः? किमर्थमिदमुच्यते? यतोहि एतेन सूत्रेण यानि यानि कार्याणि सिद्ध्यन्ति तेषां तेषां कार्याणां सम्पादनार्थम् अत्र एतत्सूत्रं तु आवश्यकमस्त्येव। पुनः किमर्थमुच्यते इति प्रश्नः कथं सञ्जातः भगवतः भाष्यकारस्य? अत्र प्रश्नः यः वर्तते तत्र कैयटः कथयति, स्थानिवद्भावेन कार्याणां सिद्धिः इति मत्वा प्रश्नः, स्थानिभावेन कार्याणां सिद्धिं मत्वा प्रश्नः वर्तते। यथा ब्रह्मबन्धु इत्यादौ प्रातिपदिकत्वादि कार्याणां स्थितिः भवति, तेन रूपेण अत्र
प्रयोजन विषये पूर्वं कात्यायनः कथयति अन्तादिवत् वचनम् आमिश्रस्यादेशवचनात् अन्तादिवत् वचनं क्रियते। किमर्थम्? आमिश्रस्य आदेशवचनात्। आमिश्र इति शब्दस्य कः अर्थः? आमिश्रस्य आदेशवचनात्। अयम् आमिश्र शब्दः कस्य बोधकः? तो आमिश्रम नाम समुदायः। आमिश्रस्य आदेशवचनं अर्थात् समुदायस्य आदेशवचनम्। आमिश्रस्य अयम् आदेशः उच्यते, अर्थात् समुदायस्य उच्यते। पूर्वपरयोः यः समुदायः वर्णयोः तत्र अयम् एकादेशः भवति। स नैव पूर्वग्रहणेन गृह्यते नापि परग्रहणेन गृह्यते। यदा पूर्वग्रहणेन गृहीतं स्यात् तर्हि स्थानिद्भावः स्यात्, परग्रहणेन गृहीतं स्यात् तर्हि स्थानिद्भावः स्यात्। किन्तु अत्र तु सः न तु पूर्वग्रहणेन गृह्यते न परग्रहणे गृह्यते। कथम् उच्यते? तद् यथा क्षीरोदके संपृक्ते आमिश्रत्वात् नैव क्षीरग्रहणेन गृह्येते नापि उदग्रहणेन गृह्येते। अर्थात् यदा कस्मिंश्चित् क्षीरपात्रे दुग्धपात्रे तत्र पयः तत्र सम्मिल्यते, तत्र तद्दुग्धं जलेन मिश्रं भवति। तो जलमिश्रितं यद्दुग्धं भवति तत्सम्मिश्रं जायते। जलदुग्धयोः समुदायः सम्पद्यते। तत्र सम्पृक्ते क्षीरोदके अत्र आमिश्रत्वात् तर्हि क्षीरमानय इत्युक्त्वा जलसम्मिश्रं यद्दुग्धं तन्नैवानीयते जलेन सम्मिश्रत्वात् तत् क्षीरं शुद्धं क्षीरं न भवति। एवं जलमान इत्युच्यमानेपि तस्य आनयनो न भवति। कथं? क्षीरसम्पृक्तं तज्जलं जायते। अतएव उच्यते भगवता भाष्यकारेण क्षीरोदके संपृक्ते आमिश्रत्वात् नैव क्षीरग्रहणेन गृह्येते नापि उदग्रहणेन गृह्येते। किन्तु एतादृशं स्वरूपं तत्र वर्तते यत् तस्य ग्रहणं स्यात् कदाचित्, इष्यते च ग्रहणं स्यादिति। तर्हि कथं तस्य ग्रहणं स्यात्? कश्चन नियमः एवं भूतः स्यात् येन तस्य ग्रहणं भवितुमर्हेत्। कदाचित् क्षीरग्रहणेनापि तस्य ग्रहणं स्यात्, कदाचित् पयोग्रहणेन तस्य ग्रहणं स्यात्। इति रीत्या अत्र भाष्यकारः कथयति तच्च अन्तरेण यत्नं न सिद्ध्यति। यदा कश्चन एवं भूतः यत्नः उपायः नास्ति तदा तस्य ग्रहणं न भवितुमर्हति। एवमेव अत्रापि यथा गुण एकादेशः, वृद्धि एकादेशः, पूर्वरूप एकादेशः, पररूप एकादेशः, एते सर्वे एकादेशाः सन्ति। पूर्वपरयोः स्थाने ते भवन्ति। तेषां पूर्वग्रहणेन ग्रहणं न स्यात्, परग्रहणेन वा ग्रहणं न स्यात् इति कृत्वा अत्र अन्तादिवच्च इति सूत्रं क्रियते। एवम् अर्थमिदमुच्यते इति अत्र समाहितम्। अत्र भगवता भाष्यकारेण एतस्य भाष्यस्य कैयटग्रन्थः, उद्योतग्रन्थः अवलोकनीयो वर्तेते। तत्र कैयटः कथयति आमिश्र समुदायस्यर्थः पूर्वपर समुदायो हि एकादेशस्य स्थानि न प्रत्येकं पूर्वपरौ इति तदाश्रयं कार्यं स्थानिवद्भावात् अप्राप्तं तेन अतिदिश्यते इत्यनेन। क्षीरोदके इति तत्र वर्तते। नियत व्यक्ति विवक्षायां
जाति प्राधान्याभावात् एकवद्भावाभावः एकवद्भावः अत्र न भवति यतोहि जातिद्वयस्य सम्मिश्रणं वर्तते तत्र जाति तत्र क्षीरग्रहणेन अर्थात् क्षीरत्वजातिविशिष्टस्य ग्रहणेन एवं पयोग्रहणेन अर्थात् पयस्त्वजातिविशिष्टग्रहणेन तत्र ग्रहणं न भवितुमर्हति तात्पर्यम्। यदि तर्हि समुदायः स्थानी न अवयवः तत्कथं यः उभयोः स्थाने भवति लभते असौ अन्यतरतः व्यपदेशं यथा खट्वर्ष्यः इत्यादौ परत्वम् अपि भवति। समुदाय व्यतिरिक्त समुदायाभावात् वस्तुत्याश्रयणेन अन्यतरतः व्यपदेश अविरोधः स्थानिद्भावे तु स्थाने साक्षात् निर्दिष्टः आश्रियते इति तत्र उचितम्। अग्रे तावत् कथयति ननु आदेशग्रहणात् आनुमानिकस्य अपि आदेशस्य स्थानिद्भावात् स्थान्यप्यानुमानिकः आश्रियते अर्थात् अनुमानिक स्थान्यादेशभावः गृहीते तेनापि तस्य धर्मस्य ग्रहणं भवितुमर्हेत्। यथा उदाहरणमत्र दत्तम् एरुः पचतु अत्र एरुः इति सूत्रं वर्तते तर्हि पचति इति भवति अत्र लोट् लकारस्य अत्र तिघटकस्य इकारस्य अत्र उकारः भवति तेन पचतु पचन्तु इति विजायते। अत्र कथं भूतः एकादेशः अत्र आदेशः वर्तते अत्र समुदाय आदेशः वर्तते सम्पूर्ण पचति इत्यस्थाने पचतु इति आदेशः भवति अत्र अनुमानिक स्थान्यादेशभावः भवति। एवम् अत्रापि तथा स्वीकुर्यात् अत्र हि इकारेण इकारान्तः स्थान्यनि अनुमीयते उकारेणापि उकारान्तः आदेशः भवति तस्य स्थानिवद्भावात् तिङन्तं पदम् इति पदसंज्ञा जायते। एवं एकादेशस्य अनुमीयमानस्थानित्व पूर्वापर आश्रयं कार्यं सिद्धं भवति पुनः एवं भूतेन आनुमानिकास्थान्यादेश भावेन सिद्धे सति पुनः एतस्य सूत्रस्य का आवश्यकता इति प्रश्नः जायते। तदा उच्यते एवं तर्हि अनलविधौ इति स्थानिद्भावः उक्तः अलविध्यर्थमिदं तथा क्षीरपेण इत्यादौ एकाजुत्तरपदेन इति णत्वम् अलविधिः अपि अन्तवद्भावात् भवति यत् हि वार्तिकम् अन्तादिवत् वचनम् अमिश्रस्यादेशवचनात् इति तदा देश ग्रहण प्रयोजन परामर्शेन एकाजुत्तरपदेन इति सूत्रायण अत्र क्षीरपेण इत्येणत्वस्य अप्राप्ति स्यात् तादृश स्वरूपस्य कथनार्थम् अत्र स्थान अनुमानिकास्थान्यादेशभावं नाङ्गीक्रियते एवं रूपेण तत्र प्रपञ्चितम्। अग्रेपि अत्र भूयान् विचारः वर्तते क्रमशः तेषां विचाराणां विवेचनं भविष्यति। अद्य अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।